श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अस्मद्गुरुपरम्परायै नमो नमः। शारीरिकमीमांसा भाष्य प्रथमाध्यायस्य प्रथमपादे द्वितीयम् अधिकरणं जन्माद्यधिकरणम्। इदमपि अधिकरणम् एकसूत्रात्मकं जन्माद्यस्य यतः इति। पूर्वतल अधिकरणे ब्रह्मविषयिकजिज्ञासा कार्या, अतः ब्रह्मविचार आरम्भः कर्तव्यः इत्युक्तम्। ब्रह्मविचारस्य आरम्भः कार्यः इति तु अभिहितं, परन्तु तद् ब्रह्म कथं ज्ञातुं शक्यं, केन प्रमाणेन अवगन्तुं शक्यं भवति? श्रुत्या इति चेत् श्रुतिः तद् ब्रह्म इदं तस्य लक्षणम् इत्येवं रूपेण लक्षणतः उपपादयति वा? लोके विद्यमानाः ये पदार्थाः वर्तन्ते तेषां लक्षणतः अवगतिः भवति। अस्य इदं लक्षणं, मनुष्यः चेत् तस्य इदं लक्षणं, पुस्तकं चेदेवम्, उपनेत्रं चेदेवम् इति तस्य वस्तुनः लक्षणतः एव अवगच्छति। तदपि जिज्ञास्यं ब्रह्म इति चेत्, ब्रह्मविचारः कर्तव्यः इति चेत् यस्य विचारः तस्य लक्षणतः तु प्रतिपत्तिः भवेत् खलु। किं तत् ब्रह्म लक्षणतः प्रतिपत्तुं शक्यते उत न? यदि लक्षणतः प्रतिपत्तुं न शक्यते तर्हि जिज्ञास्यं न भवति। लक्षणतः प्रतिपत्तुं शक्यते तदानीमेव जिज्ञास्यम् इति भवति। यदि जिज्ञास्यम् इति भवति तदानीमेव शास्त्रस्य आरम्भः, अन्यथा शास्त्रारम्भः एव व्यर्थः। अतः शास्त्रारम्भस्य कृते एव मूल आधाररूपेण इमामपि आशङ्काम् उद्भाव्य तत्र सूत्रद्वारा विषयवाक्यादिकञ्च उपादाय समाधानं प्रदर्श्य न अयञ्च शास्त्रः आरब्धव्यः एव इति च पुनः स्पष्टयन्ति अत्र। एतत् स्थूणालिखनन्यायेन शास्त्रोऽयम् आरब्धव्यः एव इत्युपपादनार्थं प्रवृत्तिः। अतः परमपुरुषं परं ब्रह्मतत्त्वम् इदं लक्षणतः प्रतिपत्तुं शक्यम् इति स्पष्टं भवति चेत् तल्लक्षणं किं? जगज्जन्मादिकारणं। जगज्जन्मादिकारणम् इति चेत् जन्मस्थितिलयकर्तृत्वं तस्मिन् परमपुरुषे परे ब्रह्मणि भवति। नाम परं ब्रह्म जगत्कर्ता इत्येवं रूपेण सिद्धं भवति। तादृशजगत्कर्तृत्वं परब्रह्मणः उपपादयितुमेव इदमधिकरणम्। अत्र किं पुनस्तद्ब्रह्म? जिज्ञास्यं ब्रह्म इत्युक्तं खलु पूर्वतने अधिकरणे। तज्जिज्ञास्यं ब्रह्म किं? किं पुनस्तद्ब्रह्म यज्जिज्ञास्यमुच्यते, यज्जिज्ञास्यत्वेन रूपेण अभिहितं प्राक्तने अधिकरणे तत्किम् इत्यत्राह जन्माद्यस्य यतः, यतः जन्मादि तद् जिज्ञास्यं ब्रह्म। यतः यस्मात् कारणात् जन्मादि जन्मस्थितिलयाः भवन्ति। अस्य कस्य? जगतः।
कीदृशस्य परिदृश्यमानस्य कथं विद्यमानस्य विचित्र स्थिर रसरूपेण विद्यमानस्य जगतः सृष्टिस्थितिलयाः यतः तद्ब्रह्म इति ब्रह्मलक्षणप्रतिपादकम् इदं सूत्रं तदवतारयति। इदमपि सूत्रं पदत्रयात्मकं जन्मादि अस्य यतः इति पदत्रयात्मकमिदं सूत्रम्। सर्वप्रथमं सूत्रस्य अर्थं विशदयति। जन्मादीति जन्मादि जन्म आदि यस्य तत्र जन्मादि खलु आदि यस्य इत्युक्ते आदि चेत् अनन्तरं किम् अनेन सृष्टिस्थितिलयं लयाः प्रलयम् इत्यर्थः। जन्मादीति सृष्टिस्थितिप्रलयं यतः यद् तद्गुणसंविज्ञानो बहुव्रीहिः बहुव्रीहिसमासः। जन्म आदिः आदि यस्य तत्र जन्मापि उपादाय तेन सह आदिशब्देन उच्यमानमपि ग्राह्यं। जन्म परित्यज्य आदिपदोक्तं न ग्राह्यं, केवलम् आदिपदोक्तमपि न। जन्म इत्येवं रूपेण तद्पदे यत् प्रोक्तं तेन सह आदिपदेन उक्तमपि संगृह्य उच्यते। अतः तद्गुणसंविज्ञानो बहुव्रीहिः बहुव्रीहिसमासः। अतद्गुणसंविज्ञानबहुव्रीहिः तद्गुणसंविज्ञानबहुव्रीहिः इति बहुव्रीहिः द्विविधा। अतः तद्गुणसंविज्ञानो बहुव्रीहिः जन्मस्थितिलयाः यतः केवलं जन्म यतः इत्यपि न, केवलं स्थितिः यतः तदपि तदिति अपि न, अपि तु केवलं लयः यतः तद्ब्रह्म इत्यपि न, त्रयमपि यतः तद्ब्रह्म। अतः तद्गुणसंविज्ञानो बहुव्रीहिः। अतः अस्य यतः इत्यभूत् जन्मादि इत्यभूत् जन्मादि अस्य यतः इति वक्तव्यम्। अस्य इति चेत् अस्य पृथिव्याम् अस्य कस्य किं शब्दः तत्र इदं शब्दः इदम् इमे इमानि अस्य अनयोः एनयोः एषाम् अस्मिन् अनयोः एनयोः एषु अस्य षष्ठीविभक्ति एकवचने रूपम्। अस्य इति चेत् कस्य इदमः प्रत्यक्षगतम् इदं शब्दस्य रूपमिदम्। इदम् इति चेत् प्रत्यक्षगतम् इत्यर्थः। प्रत्यक्षगतं किं प्रपञ्चः जगत्। अतः अस्य कीदृशस्य अचिन्त्य विविधविचित्ररचनस्य प्रपञ्चः कीदृशः जगत् कीदृशं जगत् रचनायुक्तम् अचिन्त्य रचना कीदृशी वर्तते जगतः इति चेत् विचित्ररचना वर्तते। चित्रविचित्ररचना मनुष्याणां मध्येपि वैचित्र्यं पदार्थानां मध्येपि वैचित्र्यं वृक्षाणां मध्ये वैचित्र्यं वृक्षकारणभूतबीजसृष्टौ वैचित्र्यं फलेषु विचित्रता भवनेषु विचित्रता ग्रामे विचित्रता सर्वत्रापि वैचित्र्यं। तद्वैचित्र्यमपि चिन्तयितुं न शक्यते। इदमेव विचित्रता इदमेव वैचित्र्यम् अत्र भवति इत्यपि निश्चेतुं न शक्यते। इदानीमेवं विचित्रता आगामिजन्मनि अन्यत् किमपि विचित्रं भवेत्। चित्रविचित्ररूपेणैव खलु जनिः भवति। सर्वत्रापि मनुष्यः एकशिरस्कः इत्येवं रूपेणैव नियमः। कुत्रचित् झटिति बहुशिरस्कः समुत्पन्नो भवति। दशाननवत् दृष्टाः भवन्ति समर्थाः अपि भवन्ति। अतः सर्वत्रापि सृष्टौ विचित्रता वैचित्र्यम्। अतः अचिन्त्यं चिन्तयितुमपि न शक्यते तद्वैचित्र्यम्। अचिन्त्य विविधविचित्रं तादृशरचनायुक्तम् इदं जगत्। नाम जगद्दर्शनमपि आचार्याः एवं कुर्वन्ति। जगदिति चेत् कीदृशमिति चेत् अचिन्त्य विविध विचित्ररचनायुक्तम् इदं जगत्
प्रत्यक्षतः परिदृश्यमानमिदं जगत् तादृशस्य विचित्ररचनायुक्तस्य जगतः निर्माता कः भवेत्? कश्चिदस्ति एव खलु, स एव परमात्मा। यतः इदं सर्वं भवति तद्ब्रह्म। विचित्ररचनायुक्तस्य जगतः अस्य कीदृशस्य पुनः नियतदेशकालफलभोगब्रह्मादिस्तम्भपर्यन्तक्षेत्रज्ञमिश्रस्य कीदृशस्य जगतः। जगदिति चेत् केवलम् अचेतनं वस्तु एव नास्ति, अयं चेतनः अपि जगतीतले अन्तर्भूतः। कानिचन अचिद्रूपेण भवन्ति, कानिचन केचन चिद्रूपेण भवन्ति। चिद्रूपेण ये भवन्ति ते क्षेत्रज्ञाः। क्षेत्रज्ञाः कति? असङ्ख्याः। कियन्तः? ब्रह्मादिस्तमपर्यन्ताः वर्तन्ते। ब्रह्मादिस्तम्भपर्यन्तानां च एतेषां चतुर्मुखब्रह्मादारभ्य स्तम्भम् इति तृणविशेषः। तृणोऽपि कश्चन चेतनः एव खलु, चेतनान्तर्निहितः एव तत्र। अस्मासु यथा चैतन्यः जागृतः तथा नास्ति, परन्तु चेतनः अस्ति। चेतनमिश्रः एव अयमचेतनः। चतुर्मुखब्रह्मशरीरे महाचेतनः वर्तते, मम शरीरे एतस्मिन् अचेतने शरीरे अपि चेतनः वर्तते, स्तम्भरूपेण विद्यमाने तृणेऽपि चेतनः वर्तते, अस्मिन्नपि अचेतनप्रायरूपेण कश्चन चेतनः वर्तते। अतः चेतनमिश्रः एव सर्वोऽपि। अत्रापि चेतनः अस्ति, परन्तु सः पाषाणवत् अविवेकी कश्चित् अत्र वर्तते। किञ्चित् चेतनायुक्तः तृणादिषु वर्तते। सर्वत्रापि इदं जगत् चेतनमिश्रं, ब्रह्मादिस्तम्भपर्यन्तचेतनमिश्रं जगत्। कथम् अवलोकयन्ति आचार्याः? इदं जगत् परिपूर्णरूपेण चेतनेन ओतप्रोतरूपेण मिश्रं वर्तते। कश्चन चेतनः पाषाणरूपेण सृष्टो भवति, कश्चन चेतनः तृणरूपेण भवति, अन्यः कश्चित् सस्यरूपेण भवति, अपरः फलरूपेण भवति, अन्यः प्राणिरूपेण, ब्याक्टीरिया रूपेण, कीटरूपेण, मनुष्यरूपेण, विविधमनुष्यरूपेण, भिन्नभिन्नमनुष्यरूपेण भवति। तत्तच्छरीरादिकम् उपादाय स्वीय प्रारब्धकर्मानुगुणं तत्र तत्र मिश्रो भवति, सृष्टो भवति। तदपि एतस्य चेतनस्य एतस्मिन् देहे एतावत्पर्यन्तमिति नियतिः। एतस्मिन् देशे एतत्कालपर्यन्तमिति। अस्मिन् जन्मनि गुजरात् प्रान्ते विद्यमानः आगामि जन्मनि कदाचित् तेलङ्गाणा प्रान्ते भवेत्, तत्र विद्यमानः कश्चित् चीना प्रान्ते भवेत्। तदीय प्रारब्ध कर्मानुगुणत्वेन रूपेण अयं चेतनः तत्र तत्र नियतकालदेशेन कालेन देशेन च नियतः सन् मिश्रो भवति। ब्रह्मादिस्तम्भपर्यन्तस्य चतुर्मुखब्रह्म मध्येपि चेतनः अस्ति। सः चेतनः एतावत्पर्यन्तम् इत्येवं रूपेण नियतः। अतः एवं रूपेण विचित्रा सरणिः सर्वेषां कृते। एतादृशस्य जगतः सृष्टिस्थितिलयाः यतः यस्मात् कारणात्, यतः यस्मात् कारणात् जगतः विचित्रता यद्वर्तते तदाधारेणैव तस्य स्रष्टा कीदृशः भवेत्? सामान्यः न भवितुमर्हति। सामान्यस्य एकस्य उपनेत्रस्य स्रष्टा एव एकः उत्तमः प्रतिभाशाली भवेत्, तर्हि
विस्तृतस्य अस्य प्रपञ्चस्य कश्चन स्रष्टा कीदृशो भवेत्? सः सर्वेश्वरः एव स्यात्। यतः नाम सर्वेश्वरात् कीदृशात्? अखिलहेय प्रत्यनीकात् समस्तकल्याणगुण। तस्मिन् एकः दोषः भवति चेदपि एतादृशं जगत् स्रष्टुं न शक्यते एव। एतादृशस्य जगतः नियमनं न शक्यते एव। एतदुभयं न भवति चेत् लयोऽपि न भवितुमर्हति। सः नाशयितुमपि न शक्नोति। यः कारणभूतः स एव एतत् सर्वं कर्तुमर्हति। तदधीनो भूत्वा अन्यः कश्चित् कुर्यात् नाम, यथा फैक्ट्री मध्ये मैनेजर् अधीनो भूत्वा कश्चित् कर्मकारः सर्वं निर्वहति, तद्वत्। परन्तु कश्चन महाचेतनः एकः भवेदेव। अतः स्पष्टयन्ति यतः यस्मात् कीदृशात् असाधारणान् न तस्मिन् एकोऽपि दोषः न भवेत्। निखिल हेयप्रत्यनीका हेयं नाम हेयगुणाः। हेयम् इति चेत् हातुं योग्यं। हातुं योग्यं किं? त्यक्तुं योग्यं त्याज्यं। त्याज्यम् एकोऽपि गुणो नास्ति। अवगुणः। अवगुणः कोऽपि नास्ति। कोऽपि नास्ति। निखिल हेय प्रत्यनीकस्वरूपः सः। हेयगुणस्य कृते प्रतिभटस्वरूपः। हेयस्य सम्बन्धः एव न स्यात्। एवं कल्याणानां गुणानां निधिः स्यात्। समूहः भवेत्। सर्वेपि उत्तमाः गुणाः भवेयुः, तदानीमेव कर्तुं शक्नुमः। अस्मासु सामान्यस्य एकस्य सृष्ट्यर्थमेव अनेकाः गुणाः अपेक्षिताः। अन्यथा एतादृशं स्रष्टुमपि न अर्हामः। अतः स्पष्टयन्ति अत्र यतः यस्मात् सर्वेश्वरात् निखिलहेयप्रत्यनीकस्वरूपात् कीदृशात्? सत्यसङ्कल्पात्। सङ्कल्पं करोति चेत् तत् सत्यं भवति। सङ्कल्पः इति चेत् तद् भवत्येव। वयं सङ्कल्पं कुर्मः चेत् कदाचित् भवति, कदाचित् न भवति। कदाचित् अस्माकं प्रतिभा, शक्तिः, सामर्थ्यं, बुद्ध्यादिकं कार्यं करोति, उत्तमं सृष्टं भवति। कदाचित् अनवधानादिकं भवति, दोषो अस्ति, अतः कार्यं न सिद्ध्यति। परमपुरुषः एव नास्ति, जगज्जन्मस्थितिकारणभूतः कर्ता सः। अतः तस्मिन् सङ्कल्पेऽपि कदापि वितथिः न भवति। वितथा न भवति सङ्कल्पः। यथा सङ्कल्पः तथैव भवति। अतः सः सत्यसङ्कल्पः। यद् समस्तहेयप्रत्यनीकः, समस्तकल्याणगुणाकरः, सर्वेश्वरः, अत एव अयं सत्यसङ्कल्पः। समस्तज्ञानानन्दकल्याणगुणात् कीदृशः सः? ज्ञानानन्दादि अनेककल्याणगुणसम्पन्नः। अत एव सर्वज्ञः, सर्वं जानाति। इदं स्रष्टव्यं चेत् एतद्विषयकं निखिलं ज्ञानं मत्कृते अपेक्षितं, तदानीमेव एतत् स्रष्टुं शक्नोमि। पुस्तकं स्रष्टव्यं चेत् पुस्तकविषयकं ज्ञानं पूर्णरूपेण अपेक्षितं। भवनं निर्मातव्यं चेत् भवनविषयकं परिपूर्णं ज्ञानं प्रतिभायुक्तं मयि भवति चेदेव अहम् उत्तमं भवनं निर्मातुं शक्नोमि, अन्यथा तु न। एतत् सर्वत्रापि ज्ञातमेव। एवं एतादृश विचित्रस्थिरत्रसरूपेण विद्यमानस्य प्रपञ्चस्य सृष्टिः इति चेत् तद्विषयकं परिपूर्णं ज्ञानं भवितव्यम् इति चेत् सर्वं विजानीयात्। सर्वस्यापि सृष्टिः, सर्वस्यापि नियमनं, सर्वस्यापि लयकारणत्वम् इति चेत् सर्वविषयकं सम्पूर्णं ज्ञानं भवेत्। अतः सः सर्वेश्वरः सर्वज्ञः अपि सर्वं जानाति। अस्य स्रष्टा यथा इदं जानाति तथा जगत् स्रष्टा तर्हि सम्पूर्णं जगत् जानाति। सम्पूर्णं जगत् जानाति इति चेत् सर्वं जानाति इत्यर्थः। अतः सर्वज्ञः। यतः यस्मात् इति चेत् सर्वज्ञात्
हेयप्रत्यनीकात् समस्तकल्याणगुणाकरात् सर्वेश्वरात् परमपुरुषात् केवलं सर्वं जानाति चेत् न भवति, सर्वं कर्तुं शक्तः अपि सः, कर्तुम् अकर्तुम् अन्यथा कर्तुम् अपि समर्थः, अतः सः सर्वशक्तः। कीदृशात्? यतः इत्यस्य कृते व्याख्यानं कुर्वन्ति, सर्वज्ञात् सर्वशक्तेः। सर्वशक्तिरस्ति इति चेत् तदानीं सर्वज्ञतापि अस्ति इति चेत् तदानीम् अहङ्कारी भवेत्। अहङ्कारी भवति चेत् तदानीं घमण्डु किमपि कर्तुं न प्रभवति। अस्मासु तादृश अहङ्कारः भवितुमर्हति, परमपुरुषे तु न। सः अस्मत्कृते कथमपि कुत्रापि प्रारब्धकर्मादिकं निखिलं भोक्तुम् अवकाशादिकं देयं तत् प्रदानद्वारा उत्तमगतौ नेयम् इति कृत्वैव सः तादृशकार्ये निरतः। अतः सः परमकरुणामूर्तिः, अतः परमकारुणिकः। कारुण्यं नास्ति चेत् एतन्न भवति। मातरि जननी या वर्तते तस्यां कारुण्यं नास्ति चेत् शिशोः पोषणं लालनादिकं कर्तुं न प्रभवति। तत्कृते प्रथमगुरुस्थाने स्थित्वा मार्गदर्शनमपि कर्तुं न पारयति। सः परमपुरुषः, परमकरुणामूर्तिः। अतः अस्मत्कृते अस्मत्कर्मानुगुणम् अवकाशादिकं प्रदाय अस्मद्योग्यतानुगुणम् अस्मत्कृते सृष्टिस्थानादिकं नियोज्य तत्र तत्र तादृशेषु व्यापारेषु योजयित्वा अस्मत्तः कार्यादिकं कारयित्वा अस्मान् अग्रे उन्नयति। अतः सः कर्ता यो वर्तते, यतः इत्यनेन उच्यमानः सर्वेश्वरः सर्वज्ञः परमकरुणामूर्तिः, अतः परमकारुणिकः। सः परमपुरुषः, परमात्मा। अतः सामान्य वयं पुरुषाः ये स्मः, अस्माकं सर्वेषामपेक्षयापि उत्तमः पुरुषः, उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयम् आविश्य बिभर्ति। बिभर्ति भरणं करोति सम्पूर्णं लोकं, त्रिलोकमपि प्रविश्य। सः न व्येति, सः ईश्वरः। तादृशः सः परमपुरुषः। अतः यतः परस्मात् पुंसः, यतः इत्यस्य कृते ईश्वरात् इत्येतावदेव वक्तव्यं, तत्कृते स्पष्टयन्ति। तादृशः सः परमपुरुषः हेयप्रत्यनीकः समस्तकल्याणगुणाकरः सर्वेश्वरः सर्वज्ञः परमकारुणिकः परः पुमान् परमपुरुषः। तादृशात् परमपुरुषात् किं जन्मादि जन्मस्थितिलयाः जन्मस्थितिप्रलयाः प्रवर्तन्ते। यतः प्रवर्तन्ते तद्ब्रह्म। यतः जगज्जन्मस्थितिलयाः भवन्ति तत् नाम परमकारुणिकं सर्वेश्वरं सर्वज्ञं सत्यसङ्कल्पम् अखिलहेयप्रत्यनीकं समस्तकल्याणगुणाकरं परमपुरुषतत्त्वं यद्वर्तते तत् ब्रह्म इति लक्षणतः इदं ब्रह्मतत्त्वं प्रतिपत्तुं ज्ञातुम् अवगन्तुं शक्तं भवति। लक्षणतः ज्ञातुं शक्यते इति चेत् योग्यं तद्ब्रह्म लक्षणतः शक्तुं शक्यं, प्रतिपत्तुं शक्यमिति चेत् तदानीं तद्विषयकं जिज्ञासादिकं कार्यं तद् जिज्ञास्यमेव भवति।
यदि तद् जिज्ञास्यं तदर्थं शास्त्रं तु आरम्भणीयमेव। यदि जिज्ञासा विषयमेव न भवति तर्हि तत्कृते प्रतिपादनेन किमपि न भवति, अतः शास्त्रं नारम्भणीयम्। इदानीं तद् जिज्ञास्यं यतोहि लक्षणतः प्रतिपत्तुं शक्यम्, अतः शास्त्रम् आरब्धव्यम् इत्येतावत्पर्यन्तं तात्पर्यम्। अतः सूत्रचतुष्टयमपि एकरीत्या शास्त्रारम्भसमर्थकम्। यद्यपि ब्रह्म कर्ता ब्रह्म कारणम् इत्युपपादनार्थमेव इदं सूत्रम्, परन्तु एतदुपपादनेन जिज्ञास्यं ब्रह्म यद्वर्तते तद्विषयकं प्रतिपादनं शास्त्रे आरब्धव्यम्, अतः शास्त्रम् आरम्भणीयम् इति सिद्धं भवति। अस्तु, अस्य अधिकरणस्य को विषयः? अधिकरणम् इति चेत् तदानीं विषयः भवेत्, विषयवाक्यं भवेत्, तत्र विषयः भवेत्, नाम संशयः भवेत्। संशयः अस्ति चेत् किं प्रकारकः संशयः? द्विप्रकारकः संशयो वा बहुप्रकारकः संशयो वा? तर्हि तत्र पूर्वपक्षः कः, सिद्धान्तः कः इत्यादिकं भवेत् खलु। तदानीमेव अधिकरणम् आरब्धम् इति वक्तुं शक्यते। पूर्वपक्षस्ततोत्तरं यत् तदानीं युक्तिभिः उपपादनमपि भवेत्। अतः तदानीं तत्र अत्र अस्य अधिकरणस्य विषयवाक्यं किमिति चेत् तद्भक्ति भृगुर्वै वारुणिः वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति। वरुणस्य अपत्यं पुमान् वारुणिः, सः वारुणिः भृगुः भार्गवगोत्रोत्पन्नः। वरुणं पितरं, पिता वरुणः, वारुणिः यतः, तं पितरम् उपससार, उपसमीपे ससार, सृगतौ, गतवान् इत्यर्थः, समीपम् अगच्छत्। गत्वा किं पृष्टवान्? वटुः अधीहि भगवो ब्रह्मा, मे ब्रह्म अधीहि, अध्यापय, ब्रह्मज्ञानं मत्कृते अनुग्रहं करोतु, अनुगृह्णीष्व इति प्रार्थनां करोतु। अधीहि भगवः, भगवः इति सम्बोधनं, हे भगवः मे ब्रह्म अधीहि, अध्यापय इत्यर्थः। अध्यापनं कुरुष्व, नाम ब्रह्मविषयक उपदेशं कुरुष्व, ब्रह्मोपदेशं कुरुष्व। अत एव ब्रह्मोपदेशः इत्युच्यते उपनयनसंस्कारस्य कृते। उपनयनसंस्कारं कृत्वा गच्छति चेत् तदानीं ब्रह्मोपदेशार्थम् अर्हः इत्यर्थः। गायत्र्यादिकम् उपदिश्य तत्र व्रतादिकम् आचरते चेत् तदनन्तरं तत्कृते सुप्रसन्नः गुरुः ब्रह्मविषयक उपदेशादिकम् उपनिषत् शास्त्रस्य अर्थादिकं निखिलमपि स्पष्टरूपेण उपपादयति। तदर्थं पूर्ववृत्तत्वेन रूपेण वेदाध्ययनं कार्यते। वेदस्य अर्थावबोधः भवेदिति कृत्वा पुनः अङ्गाध्ययनमपि निखिलं कार्यते। एवञ्च वेदवेदान्तविद्भवति। अतः एषः वरुणं पितरम् उपससार, साक्षात् पितरमेव गुरुत्वेन रूपेण उपादाय तम् उपसृत्य प्रार्थनां करोत्। तदानीं सः वक्ति एतन्न जानाति वा, यतः जगज्जिन्मस्थितिलयाः तद्ब्रह्मा इति वक्ति। इमानि भूतानि पृथिव्यप्तेजो वायु आकाशादिरूपेण विद्यमानानि यानि भूतानि वर्तन्ते तानि यतः जातानि, जातानि च इमानि येन जीवन्ति, येन कारणेन जीवन्ति। यतः जातानि येन कारणेन च इमानि सर्वाण्यपि भूतानि, नाम निखिलं भूतजातं चेतनाचेतनात्मकं जगत्। यत् आचार्येण उक्तं खलु भाष्ये, विचित्र चित्र विविध विचित्र अचिन्त्य विविध विचित्र रचना
रचनारूपेण विद्यमानमिदम् इति तत्तादृशम् अतः जातं च इदं निखिलं येन कारणेन जीवति निखिलं जीवति संपूर्णः सर्वे जीवन्ति इत्यर्थः यत् प्रयन्त्यभिसंविशन्ति यत् परं ब्रह्म यत् कारणं प्रकर्षेण यन्ति कदा अन्ते लयसमये अन्यत्र कुत्रापि न गच्छन्ति प्रकर्षेण कारणमेव अभिमुखं गच्छन्ति कारणाभिमुखमेव गच्छन्ति कथं गच्छन्ति अभीतः गच्छन्ति सर्वतः आप कुछ भी करो मुझे सब कुछ करके वहाँ ही पहुँचना ऐसा ही बोलते हैं ना हम भी सब कुछ करके मुझे तो वहाँ ही पहुँचना गुरुजी वो तो कहते हैं कि प्रयन्ति प्रकर्षेण गच्छन्ति अभीतः प्रयत्नं कृत्वा सम्यक विष प्रवेश प्राप्नुवन्ति तो वो गुरुजी कहते हैं कि वो माया में लीन हो जाते हैं सब वो क्या गुरुजी माया में लीन हो जाते हैं माने प्रपंच में माने भगवान से दूर हो जाते हैं वो जो भगवान के भक्त नहीं वही और जो भक्त है वो भगवान में परंतु सह माया में लीन हो गया तो भी आज नहीं कल आगे जन्म अगले जन्म में अगले से अगले जन्म में कितने भी जन्म हो परंतु अंत में यहाँ ही आना है कंप्यूटर एनालिस्ट आज उसमें चले गए हैं वेद पढ़ना था पढ़ते थे वहाँ चले गए तो भी आगे जन्म में वापस आएंगे कहाँ जाएंगे आना है प्रकर्षेण एतत् सर्वमपि अभिसंविशन्ति इसलिए बोलते हैं आज जानो नहीं तो कल जाना पड़ेगा जानना पड़ेगा आजे जानो नहीं तो काले जानू पड़ से यत् प्रयन्ति अभिसंविशन्ति तद्विषयक जिज्ञासां कुरुष्व क्योंकि तद्ब्रह्म तदेव ब्रह्म इसलिए आपने क्या पूछा अधि भगवो ब्रह्म तदेव ब्रह्म तद्विषयक जिज्ञासां कुरुष्व नाम तद्विषये ज्ञातुम् इच्छां प्रकाश्य प्रवृत्तो भव तद्विषये यदि भवान् विचार विमर्शादिकं परामर्शादिकं सर्वं करोति शोधादिकं करोति संशोधनादिकं करोति तदानीं तद्ब्रह्म ज्ञातं भवति इति तत्र श्रूयते श्रुतिवाक्यं तैत्तिरीयोपनिषदि भृगुवल्याम् इदं वाक्यं प्रथमे अध्याये प्रथमे खण्डे आयाति प्रथमे मन्त्रभागे एव अस्ति तत्र तु संशयो भवति यतोहि यतः इत्युक्तं यस्मात् इत्युक्तं यस्मिन् इत्युक्तं येन इत्युक्तं यतः यच्छब्देन उक्तं तद्ब्रह्म इत्युक्तं तर्हि यतः इत्युच्यमानं किं तत् इति तु भवत्येव खलु अतः अत्र संशयः अस्मात् वाक्यात् ब्रह्म लक्षणतः प्रतिपत्तुं शक्यते न वा इति इदं वाक्यमस्ति एतस्मात् वाक्यात् ब्रह्म लक्षणतः ज्ञातुं शक्यते अथवा न इति संशयः न शक्यते इति पूर्वपक्षः शक्यते इति सिद्धान्तः न शक्यते इति वक्तॄणां पूर्वपक्षिणां का युक्तिः इति चेत् तद्वत् न शक्यमिति न तावत् जन्मादयः विशेषणत्वेन ब्रह्म लक्षयन्ति अनेकविशेषणव्यावृत्तेन ब्रह्मणः व्यावृत्तत्वेन ब्रह्मणः अनेकत्वप्रसक्तेः विशेषणत्वं हि व्यावर्तकत्वम् देखिए कस्यापि एकस्य लक्षणम् इति भवति चेत् विशेषणरूपेण एकं लक्षणं भवति प्रकारः भवति अथवा उपलक्षणरूपेण भवति एतद्वयमेव विशेषणरूपेण एतद् भवति इति वक्तुं न शक्यते
किं जगत्कारणम् इत्युच्यते ये यतः येन यस्मिन् इत्युक्तं यतः जायते येन जीवन्ति यस्मिन् लयन्ति यन्ति स्थितिकारणं सृष्टिकारणं स्थितिकारणं प्रलयकारणम् इत्यभूत् यदि सृष्टिकारणत्वं स्थितिकारणत्वं लयकारणत्वम् इति विशेषणत्रयम् उच्यते तर्हि विशेषणत्रयं किमर्थं वक्तव्यं? त्रयमुक्तं चेत् त्रयमपि भिन्नं भिन्नम् इति भवति। त्रयं भिन्नं भिन्नम् इति चेत् सृष्टिकारणं ब्रह्म स्थितिकारणं ब्रह्म लयकारणं ब्रह्म इत्यभूत्। विशेषणानां बहुत्वे ब्रह्म अपि बहु भवति, एकं ब्रह्म इति सिद्धं न भवति। किम् एकब्रह्मवादः अथवा बहुब्रह्मवादः उच्यते? अथापि विशेषणत्वेन ब्रह्मलक्ष्य अनेकविशेषणव्यावृत्तत्वेन ब्रह्मणः अनेकत्वप्रसक्तेः, क्योंकि एक एक विशेषण भी बोलने का कारण क्या है? एक विशेषण से वो चीज दूसरा विशेषण युक्त से अलग हो जाता है। विशेषणं नाम किं? व्यावर्तकं विशेषणं। व्यावर्तकं नाम पृथक् कारकम् इत्यर्थः। पृथक् कारकं जो पृथक् करता है, अलग करता है। व्यावर्तकत्वं विशेषणस्य लक्षणं। तो त्रयं विशेषणं युक्तं चेत् त्रिविधं ब्रह्म इत्यभूत्। अतः व्यावर्तकत्वे विशेषणत्वं हि व्यावर्तकत्वम्, अतः अनेकत्वप्रसक्तेः प्रसक्तिः ब्रह्मणः। ये कैसे होगा? बहु विशेषण युक्त भी एक वस्तु एक चीज होता है। हमारा भी प्रयोग है सृष्टि स्थिति लय सृष्टिकारणं स्थितिकारणं लयकारणं ब्रह्म इति किमर्थं वक्तुं न शक्यते? विशेषणं पृथक् व्यावर्तकं भवति चेत् सृष्टिकारणात् एतत् पृथक् इति किमर्थं स्यात्? सत्यं लोके अस्ति, परन्तु लोके अनेकविशेषणयुक्तमपि एकं वस्तु अस्ति। तदर्थम् उदाहरणं दर्शयति। देवदत्तः श्यामो युवा लोहिताक्षः समपरिमाणः। देवदत्तः नाम कः? कश्चन पुरुषः, सः श्यामः, युवा लोहिताक्षः, एवञ्च समपरिमाणः नाम आप्रनखात् यद् समः पूर्णरूपेण यद् अवयवादिकं यावद् वर्तितव्यं तावदेव अस्ति, न्यूनातिरेकादिकं नास्ति। तदानीं आ तो सारू छे, आ तो सारू छे, बांधो शरीर में। तो तदानीं समपरिमाणत्वं दृश्यते। तस्मिन्नेव युवत्वमपि आयाति। युवत्वं लोहिताक्षत्वं समपरिमाणत्वं सर्वं विशेषणमेव। निखिलं विशेषणम् एकमेव वक्ति। विशेषणभेदात् देवदत्तभेदः इत्येवं रूपेण उच्यते वा? युवा लोहिताक्षः अन्यः, लोहिताक्षः देवदत्तः अन्यः, युवा देवदत्तः अन्यः, समपरिमाणः देवदत्तः अन्यः इत्येवं रूपेण तु नोच्यते। विशेषणबहुत्वेपि एकं विशेष्यम् इत्येवं रूपेण यथा अवबोद्धुं शक्यते, तथा सृष्टिकारणं स्थितिकारणं लयकारणं तु एकमेव ब्रह्म इति भवेदेव खलु इति कदाचित् विचिन्ता भवेत्। तद्भक्ति इत्यत्र विशेषणबहुत्वेति बहुत्वेपि एक एव देवदत्तः प्रतीयते इति एवमत्रापि एकमेव ब्रह्म भवति इति आक्षेपो भवति चेत् नैवं। तत्र प्रमाणान्तरेण ऐक्यप्रतीतेः ज्ञातः देवदत्तः तस्मिन् विशेषणत्रयमुच्यते। देवदत्तः कश्चन पुरुषः, सः अवगतः कस्यचित् परिवारस्य इति,
तदानीम् उच्यते तद्ग्रामे द्वित्राः देवदत्ताः वर्तन्ते योऽयं लोहिताक्षः समपरिमाणः युवा वर्तते तमानय प्रत्यक्ष प्रमाणं तमानय इत्युच्यते। नाम ज्ञाते देवदत्ते विशेषणत्रयम् उच्यते तत्। इदं तु ज्ञातमेव न ब्रह्म। ज्ञातं वा ब्रह्म? इदानीं ज्ञातुं प्रवृत्तिः, अज्ञातं ब्रह्म। ज्ञाते वस्तुनि विशेषणचतुष्टयम् एकम् उक्त्वा तद्विषयकपरिज्ञानं प्राप्तुं प्रयासः क्रियते चेत् तदानीं बहुत्वम् एकं विशेष्यम् उपपादयितुं समर्थं भवति इति वक्तुं शक्यते। अत्र तु एवं नास्ति। विशेष्य अतः वदन्ति तत्र प्रमाणान्तरेण ऐक्यप्रतीतिः अन्यप्रमाणेन तस्मिन् एकस्मिन्नेव देवदत्ते एतद्विशेषणत्रयं भवति इति एकत्वम् अवगतं भवति। अत्र तु एकस्मिन्नेव विशेषणानां तत्र तु एकस्मिन्नेव देवदत्ते विशेषणानां सर्वेषां केषां युवात्व लोहिताक्षत्व समपरिमाणत्वादीनां श्यामत्वादीनाम् उपसंहारः एकस्मिन् भवति। अत्र तु अन्यथा तत्रापि व्यावर्तकत्वेन अनेकत्वम् अपरिहार्यं। यदि तत्र पूर्वमेव ज्ञातं न तदा तद्देवदत्तव्यक्तिः तर्हि तत्रापि अनेकत्वम् अपरिहार्यं। तत्र तु ज्ञातम् अवगतः देवदत्तः, अवगते देवदत्ते विशेषणबहुत्वोक्तिः। अत्र तु ब्रह्म तु अवगतमेव नास्ति, अज्ञातं परं ब्रह्म। अत्र तु अनेनैव विशेषणेन विलक्षि। अत्र तु अन्येन केनापि तत्तु सतदेवदत्तः एतद्ग्रामीणः एतद्देशीयः एतद्गृहस्थः एतत्परिवारे विद्यमानः तस्य स्वरूपम् एतादृशम् इत्येवं रूपेण उच्यते। अनेकविशेषणत्वं तस्मिन् भवति। अत्र तु ब्रह्म अवगतमेव नास्ति। इदानीम् एतस्मात् लक्षणादेव लक्षयितुम् इष्यते। लिलक्षयिषितं नाम लक्षयितुम् इष्टं, लक्षणेन अभिधातुम् इष्टं लिलक्षयिषितं। लक्षणेन अभिधातुम् इष्टं, लक्षयितुम् इष्टं लिलक्षयिषितं। लक्षयितुम् इच्छति इति लिलक्षिषति। अत्र लिलक्षयिषितम् इदं तप्रत्ययान्तमपि सन्नन्तप्रयोगः। एकस्मिन्नेव अत्र तु अनेनैव विशेषणेन लिलक्षयिषितत्वात् ब्रह्मणः प्रमाणान्तरेण ऐक्यं न अवगतम्। ऐक्यम् अनवगतं न ज्ञातम् इत्यर्थः। अवगतिः नाम ज्ञानं, न अवगतं नाम न ज्ञातम्। ऐक्यं प्रतीतं न भवति, एकस्मिन् न भवति। व्यावर्तकभेदेन ब्रह्मबहुत्वम् अवर्जनीयम्। अतः ब्रह्मबहु भवत्येव। व्यावर्तकस्य भेदात् ब्रह्मापि बहु भवत्येव। ब्रह्मशब्द ऐक्यात् ब्रह्मशब्दः तु एकमेव अस्ति। किमस्ति? ये यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्ब्रह्म इति। ब्रह्म इति एकमेव अस्ति पदम्। यतो वा इमानि भूतानि जायन्ते ब्रह्म, येन जातानि जीवन्ति तद्ब्रह्म, यत्प्रयन्त्यभिसंविशन्ति तद्ब्रह्म इति। ब्रह्मपदत्रयं तु नास्ति, एकमेव वर्तते। अतः ब्रह्मशब्द ऐक्यात् अत्रापि ऐक्यं प्रतीयते इति न हि वक्तुं शक्यम् इति न इति चेत् न। अज्ञातगोव्यक्तेः जिज्ञासोः पुरुषस्य खण्डो मुण्डो पूर्णशृङ्गो गौः इत्युक्ते गोपद ऐक्येपि खण्डत्वादि व्यावर्तकभेदेन गोव्यक्तिबहुत्वप्रतीतेः। पश्यन्तु, कश्चित् गोव्यक्तिमेव न जानाति, तत्सविधे गत्वा सर्वप्रथमं गौः कः, खण्डो मुण्डः पूर्णशृङ्गो गौः इति वदति चेत् सः किं जानाति? खण्डमुण्डपूर्णशृङ्गत्वादिविशिष्टम् एकं, तदेव तस्य लक्षणम् इति जानाति।
किमर्थमिति चेत् तत्कृते तु तादृशं ज्ञानं नास्ति। त्रयाणां तु समपरिमाणं नास्ति। ज्ञायते सः खण्डोमुण्डपूर्णशृङ्गो गौः इति एतादृशखण्डः गौः, मुण्डः गौः, पूर्णशृङ्गः गौः इत्येव विशेषणं भिन्नं भिन्नम्। अतः गौः अपि भिन्नं भिन्नम् इत्येवं रूपेण नैव जानाति। अज्ञातगौव्यक्तिः, अत्रापि अज्ञातब्रह्मव्यक्तिः तत्कृते उच्यते चेत् किं भवति? ब्रह्मभूतप्रतीतिः एव भवति। जन्मस्थितिलयकारणं ब्रह्म, जन्म स्थितिलय ब्रह्म, स्थितिकारणं ब्रह्म, जन्मकारणं ब्रह्म, लयकारणं ब्रह्म इत्येवं रूपेण अवगच्छति। खण्डो मुण्डः पूर्णशृङ्गो गौः यद्यपि एकं तत्, परन्तु सर्वप्रथमम् अज्ञातगौव्यक्तेः उपपादनं क्रियते। तदानीं सः किं जानाति? खण्डो गौः, मुण्डो गौः, पूर्णशृङ्गो गौः इत्येव जानाति। अज्ञातगौव्यक्तेः जिज्ञासोः पुरुषस्य खण्डोमुण्डः पूर्णशृङ्गो गौः इत्युक्ते यद्यपि गोपद ऐक्यम् एकस्मिन्नेव उच्यते इत्येवं रूपेण न भवति। सः गोव्यक्तिं न जानाति। अतः विशेषणबहुत्वात् गोव्यक्तिबहुत्वमेव सः अवगच्छति। खण्डत्वादि व्यावर्तकभेदेन, व्यावर्तकं यतो विशेषणस्य व्यावर्तकत्वं लक्षणम्, अतः व्यावर्तकभेदेन व्यावर्त्यभेदः इत्येवं रूपेण गोव्यक्तिबहुत्वप्रतीतिः एव तत्कृते भवति। अज्ञातगोव्यक्तेः कृते अज्ञातगोव्यक्तिः एवमेव विजानाति। ब्रह्मव्यक्तयो एवमेव ब्रह्मव्यक्तयोपि बह्व्यः स्युः। कुतः? अज्ञातब्रह्मव्यक्तिः अयम्। अतः ब्रह्मव्यक्तिविषये किमपि ज्ञानं नास्ति, तस्मादेव लक्षणं, लक्षणतः प्रतिपत्वं प्रभवति। तर्हि इदानीं एतत् सर्वं विशेषणं, विशेषणं चेत् विशेषणभेदेन विशेष्यभेदः इत्येव खलु प्रतीतिः भवति। अत एव विलक्षयिते विशिते वस्तुनि येषां विशेषणानां सम्भूय लक्षणत्वमपि अनुपपन्नम्। विलक्षयिते वस्तुनि, लक्षयितुमिष्टे वस्तुनि सम्भूय एकं लक्षणं तस्य इत्येतदपि न सम्भवति। एतल्लक्षणं सम्भूय भवति वा व्यावर्तकभेदेन भिन्नं भवति वा इति चेत् सम्भूयापि न भवति, व्यावर्तकभेदेन भिन्नरूपेणापि न भवति। अतः इदं ब्रह्म लक्षणतः प्रतिपत्तुमेव न शक्यं, ज्ञातुमेव न शक्यम्। अतः विलक्षयिते वस्तुनि, लक्षयितुमिष्टे वस्तुनि नाम ब्रह्मणि येषां विशेषणानां, केषां जन्मकारणत्व, स्थितिकारणत्व, लयकारणत्वरूपेण विद्यमानानां विशेषणानां सम्भूय एकस्य लक्षणम् इत्येतदपि न अनुपपन्नं। कुतः? अज्ञातव्यक्तिः सः न। अतः विशेषणरूपेण ब्रह्म अवगन्तुं न शक्यं। कुतः? विशेषणस्य व्यावर्तकत्वम् इत्येवं रूपेण विद्यमानत्वात्। अस्तु, उपलक्षणरूपेण भवतु। उपलक्षणम् इति चेत् किं भवति? उपसमीपे लक्षणं नाम एकं समीपे समादाय तदाधारेण तस्य ज्ञानं। कुत्र भवति इति चेत् तत्कृते उदाहरणं दर्शयति। केदाराः कृषिभूमिः बहूनां वर्तते, 100 जनानां कृषिकाणां क्षेत्रमत्र अस्ति। तर्हि देवदत्तस्य योऽयं यदिदं कृषिक्षेत्रमस्ति, केदारः वर्तते, तस्य क्रयणं मया कर्तव्यं, तदर्थं गच्छामि। देवदत्तस्य केदारः कः? वहाँ पर बैठा है ना एक सारस पक्षी, वो है उनका। वो कितने देर तक रहेगा? वो उड़ के चला गया तो चला गया, परंतु वो पेड़ है ना, वो बोलेंगे। मैंने पेड़ के आधार से उसको समझना, सारस पक्षी के आधार से उसको समझना। लक्षणस्य समीपम उपलक्षणम।
ब्रह्म तत्त्वस्य कृते इदम् उपलक्षणमिति चेत् पूर्वम् एकेन आकारेण ज्ञातं चेत् तदानीम् उपलक्षणं भवति। केदारं मया ज्ञातम्, अतः तत्समीपे विद्यमानं तस्य देवदत्तस्य केदारः इति वदामि चेत् तदानीं ज्ञायते। ब्रह्म तु पूर्वं केनापि आकारेण ज्ञातमेव न, आकारान्तरेण अन्येन आकारेण अज्ञातत्वात् अनवगतत्वात् आकारान्तरमेव प्रतीतं न भवति चेत् उपलक्षणविधया तद् वक्तुमेव न शक्यते। अतः स्पष्टयन्ति नापि उपलक्षणत्वेन लक्षयन्ति आकारान्तर अप्रतीतेः। उपलक्षणत्वेनापि इदं जगज्जन्मस्थितिलयकारणत्वं ब्रह्मलक्षणं न भवति। अन्यः आकारः आकारान्तरः। ब्रह्म येन केनापि आकारेण ज्ञातं चेत् तादृशं ब्रह्म जगज्जन्मस्थितिलयकारणम् इति इदानीम् उपलक्षणरूपेण ज्ञातुं शक्नोति। परन्तु आकारान्तरेण ज्ञातमेव न, आकारान्तरेण प्रतीतेः नापि उपलक्षणत्वेन इमानि लक्षयन्ति। नाम यतो वा इमानि भूतानि इत्यादि लक्षयन्ति। उपलक्षणानाम् एकेन आकारेण प्रतिपन्नस्य केनचित् आकारान्तरेण प्रतिपत्तिहेतुत्वं हि दृष्टम्। उपलक्षणमिति चेत् एकेन आकारेण ज्ञातस्यैव प्रतिपन्नत्वं ज्ञायते। कुत्र उदाहरणं दर्शयति। यत्र अयं सारसः सः देवदत्तकेदारः पास। यत्र अयं सारसः स देवदत्तकेदारः इत्यादिषु आकारान्तरेण प्रतिपत्तिहेतुत्वं दृष्टं। तत्र तु नास्ति, अतः न भवति। ननु च सत्यं विज्ञानमनन्तं ब्रह्म इति प्रतिपन्नाकारस्य जगज्जन्मादीनि उपलक्षणानि भवन्ति न भवति खलु। तैत्तिरीय आरण्यके एव सत्यं ज्ञानमनन्तं ब्रह्म इत्युक्तं। सत्यस्वरूपं सत्यलक्षणयुक्तं ज्ञानस्वरूपम् एवञ्च अनन्तस्वरूपं ब्रह्म इत्युक्तं। सत्यज्ञान अनन्तरूपेण विद्यमानं यद् ब्रह्म वर्तते तस्य इदम् आकारान्तरम् इति किमर्थं न भवति? अतः उपलक्षणविधया भवति खलु इति न। कुतः इतरेतरप्रतिपन्नाकारापेक्षत्वेन उभयोः लक्षणवाक्ययोः अन्योन्याश्रयणात्। देखिए तदानीं सत्यं ज्ञानमनन्तं ब्रह्म तल्लक्षणमिति उच्यते चेत्, तद् लक्षणमिति उच्यते चेत्, तत् असाधारणं लक्षणं चेत् तत्कृते आकारान्तरं किम्? तदानीं जन्मस्थितिलयकारणं ब्रह्म यद्वर्तते तत् सत्यं ज्ञानमनन्तं ब्रह्म इति वक्तव्यं भवति। यदि जन्मस्थितिलयकारणं ब्रह्म इत्युच्यते तत्कृते आकारान्तरं किम् इति चेत् सत्यं ज्ञानमनन्तं ब्रह्म इत्यनेन उक्तं। सत्यज्ञानानन्तत्वेन विशिष्टं यद् ब्रह्म वर्तते तस्य आकारान्तरमिदं, तदादृश आकारान्तरविशिष्टं ब्रह्म तस्य इदम् उपलक्षणम् इति वक्तव्यं भवति। तर्हि अन्योन्याश्रयम् एतस्मात् इदं वा एतस्मात् तद्वा इति परस्पराश्रयो दोषः। अतः सत्यं ज्ञानमनन्तं ब्रह्म इत्याकारक आकारान्तरेण प्रतिपन्नस्य इदम् आकारान्तरम् इत्यपि वक्तुं न शक्यते। जगज्जन्मस्थितिलय कारणरूप आकारान्तरेण प्रतिपन्नस्य सत्यं ज्ञानमनन्तं ब्रह्म इत्याकारकं लक्षणम् इत्यपि वक्तुं न शक्यते इति अन्योन्याश्रयप्रसङ्गः भवति। अतः लक्षणतः ब्रह्म प्रतिपत्तुं न शक्यते एव इत्येवं रूपेण पूर्वपक्षे प्राप्ते अभिधीयते। किमिति? जगत्सृष्टिस्थितिप्रलयैः उपलक्षणभूतैः ब्रह्म प्रतिपत्तुं शक्यते। ब्रह्म लक्षणतः प्रतिपत्तुं शक्यते। कथं? जगज्जन्मस्थितिप्रलयैः। कीदृशलक्षणैः? उपलक्षणैः। उपलक्षणमिति चेत् तदानीम् आकारान्तरं किम्? आकारान्तरं ब्रह्म इति पदमागतं खलु, तत्रैव आगतं। ब्रह्म ब्रह्मवेद ब्रह्मैव भवति सर्वत्र प्रोक्तं। ब्रह्मवेद इति चेत् किमर्थः? ब्रह्म यत् निरतिशयं बृहत् यत् तत् इत्यर्थः। निरतिशयबृहत्वेन रूपेण प्रोक्तं यद् ब्रह्म वर्तते तस्य
जगत् सृष्टि स्थिति लय कारणत्वम् आकारान्तरम् जगत् सृष्टि लय कारणत्वम् उपलक्षणम् आकारान्तरं किमिति चेत् निरतिशयं बृहत् निरतिशयबृहत्वं नाम किं सीमारहितं बृहत्वं कथं स्वरूपेणापि बृहत् लक्षणेनापि बृहत् गुणेनापि बृहत् अखिल हेय प्रत्यनीक समस्त कल्याण गुणाकरत्वादिकं यत् गुणादिकं वर्तते तेनापि तद् बृहत् ब्रह्म तत् बृहत् ब्रह्म कीदृशं चेत् विश्वरूपं ब्रह्म प्रपञ्चरूपं ब्रह्म तत् तादृश तत्समानम् अन्यत् किमपि बृहत् तत्तत् नास्ति अतः निरतिशयं बृहत् स्वरूपेण गुणैश्च यत् बृहत् इत्येवं रूपेण आकारान्तरेण प्रतिपन्नं तस्य इदानीम् उपलक्षणम् इदं किमिति सृष्टिस्थिति लयकारणत्वम् इति उपलक्षणविधेयाभूत् खलु आकारान्तरेण प्रतिपन्नस्यैव तस्य इदं लक्षणमुच्यते सत्यं ज्ञानमनन्तं ब्रह्म इत्येतदपि लक्षणमेव उपलक्षणमेव निरतिशय बृहत्वेन रूपेण विद्यमानस्य तस्य परं ब्रह्मतत्त्वस्य एतत् सत्यं ज्ञानम् अनन्तम् इत्याकारकमपि उपलक्षणमेव तदानीम् अन्योन्याश्रयप्रसक्तिः नास्ति अतः स्पष्टयति पश्यन्तु जगत् सृष्टिस्थितिप्रलयैः उपलक्षणभूतैः ब्रह्मप्रतिपत्तुं शक्यते नहीं भोः उपलक्ष्य आकारान्तरप्रतिपत्तिः नास्ति इत्युक्तं खलु वदति न च उपलक्ष्य आकार व्यतिरिक्त आकारान्तर अप्रतिपत्तेः ब्रह्म अप्रतिपत्तिः इति उपलक्षणं वक्तव्यं चेत् उपलक्ष्यभूतं यत् ब्रह्म वर्तते तत्कृते आकारान्तरेण प्रतिपन्नं भवेत् प्रतिपत्तिः ज्ञानं भवेत् ज्ञातस्य नाम ज्ञातस्य केदारस्य यत्रायं सारसः सः देवदत्तकेदारः इत्येवं रूपेण केदार नाम देवदत्तकेदारत्व अवगमनार्थं सारसपक्षिसम्बन्धलक्षणत्वम् उक्तं भवति ज्ञातस्य एवमत्र आकारान्तरप्रतिपत्तिरेव नास्ति इत्युक्तं खलु एतत् कथं भवति इति न च वाच्यं ब्रह्म अप्रतिपत्तिः इति न कुतः उपलक्ष्यं हि यद्वर्तते ब्रह्म तत् बृहत् किम् अनवधिकातिशयं बृहत् ब्रह्मणञ्च उपलक्ष्यं यद् ब्रह्म वर्तते तत् कीदृशम् अनवधिकातिशयं बृहत् तस्य बृहत्वस्य अवधिरेव नास्ति अतिशयं ब्रह्म तत् अतिशयस्य कृते तस्य अवधिरेव नास्ति अतः अनवधिकातिशयं बृहत् तत् कथं ज्ञातं ब्रह्म इत्यत्र बृहत् धातुरस्ति खलु तद् धातुना एव अवगतं तदेव वदति बृहत् धातोः एव ब्रह्मणम् इत्यर्थत्वात् तदर्थत्वात् तदुपलक्षणभूताश्च तादृश बृहद्धातुना प्रोक्तं यत् ब्रह्मणत्वं वर्तते अनवधिकातिशय बृहत्वं वर्तते तेन उपलक्ष्यभूताः जगज्जन्मस्थितिलयाः वो ब्रह्म बृहत् है बहुत बृहत् ब्रह्म इसीलिए एतादृशलक्षणयुक्तं बृहत् ब्रह्म यद्वर्तते तस्य उपलक्षणाकारः जगज्जन्मस्थितिलयाः जगज्जन्मस्थिति लयकारणत्वं तदेव यतः येन यत् पश्यन्तु अत एव तत्र उपनिषद्वाक्ये यतो वा येन यत् प्रयन्ति इत्येवं रूपेण यत् शब्देन उच्यते यत् इत्येवं रूपेण भवति सर्वनामशब्दः सर्वनाम्नां प्रसिद्धवन्निर्देशः सर्वनाम्ना यदा उच्यते कदा उच्यते पूर्वं ज्ञातं चेत् पूर्वं ज्ञातं न चेत् तर्हि सर्वनाम प्रयोग एव न भवति
तर नामान आधारण असाधु बोले तो असाधु आ बोले तो ज्ञात साधु को ही असाधु बोल सकते हैं। आम ज्ञातोऽयं साधुः अद्य आगच्छति, सः साधुः अत्र आगच्छति अद्य, सः इत्यनेन ज्ञातः एव भवेत् सर्वनाम। अतः यत् शब्देन प्रसिद्धवन्निर्देशात्, प्रसिद्धवन्निर्देशः कस्य केन प्रसिद्धिः अभूत्? ब्रह्म इत्यनेनैव प्रसिद्धः। बृहद्धातुयोजितेन पदेन ब्रह्मपदेनैव योऽयं ज्ञातः अवगतः आकारान्तरेण प्रतिपन्नः तस्यैव लक्षणमुच्यते। अतः उपलक्षणमिदम्। अतः उपलक्षणाकारेण अयं परमपुरुषः परं ब्रह्म प्रतिपत्तुं शक्यः। अतः लक्षणतः प्रतिपत्तुं शक्यं परं ब्रह्म। अतः लक्षणमुच्यते, प्रतिपत्तुं न शक्यम् इति वक्तुं न शक्यते इति तात्पर्यम्। वदन्ति निर्देशेन यथा प्रसिद्धि जन्मादिकारणम् अनुद्यते, प्रसिद्धिम् अनुसृत्य जन्मादिकारणत्वं तस्य उपलक्षणाकारः उच्यते। केन? प्रसिद्धिः कुत्र अभूत्? पूर्वं बहुत्र अभूत्। सदैव सौम्येनमग्र आसीत्, एकमेव अद्वितीयं सर्वमुच्यते। द्वितीयं तृतीयम् आगन्तुमेव अवकाशो नास्ति। ब्रह्म बहुत्वम् इति वक्तुमेव न शक्यते। एक ही ब्रह्म, सदैव एकमेव अद्वितीयं, द्वितीयरहितत्वम् उक्तं। तर्हि जगज्जन्मस्थितिलयकारणम् इति एकमेव स्यात्। जन्मकारणं, स्थितिकारणं, लयकारणम् इति विशेषणबहुत्वात् ब्रह्मबहुत्वम् इत्यपि आक्षेपो न भवति। अतः विशेषणरूपेण उक्त्वापि तद्वक्तुं न शक्यते। अतः स्पष्टयन्ति सदैव सौम्येनमग्र आसीत् एकमेवाद्वितीयं तत् ऐक्षता सङ्कल्पमकुरुता। अहमेव बहु भवेयमिति बहु ऐक्षता इच्छामकुरुता। किमिति? बहुस्यां प्रजायेय इति। अहमेव बहु भवेयम् इति सङ्कल्पं कृत्वा, सत्यसङ्कल्पः, सङ्कल्पं कृत्वा झटि तत् तेजो असृजत। गुरुजी ऐसा भगवान ने संकल्प किया कि मैं संकल्प किया मैं बहु। ऐसा क्यों किया संकल्प गुरुजी? क्योंकि मेरे में ही शरीर में ये सब है, मैं उनसे अलग नहीं हूँ। अचेतन चेतन इत्येवं रूपेण विद्यमानाः सर्वेपि मम शरीरे एव वर्तन्ते, मम शरीरभूताः। उनको तो मुझे जीने का अवकाश देना है, इसलिए मुझे पहुंचना है। समझ में आया? काम करने के लिए किसी को भेजना नहीं है, काम करने के लिए मुझे पहुंचना है। साक्षात् वा परोक्षेण वा मम प्राप्तिः भवति चेदेव तत्र कार्यं भवति। साक्षात् वा परोक्षेण वा स्वामी जी यहाँ है ऐसा मालूम होगा तो ही प्रतिष्ठान चलेगा, नहीं तो नहीं चलेगा। है ना? हर एक संस्था ऐसा ही, हर एक कंपनी ऐसा ही। तो भगवान का ये बड़ी कंपनी है, उसको पहुंचना पड़ेगा। कैसे पहुंचेंगे? सर्वज्ञ है, सर्वशरीरो भवति, सर्वत्रापि अंतर्यामी रूपेण प्रविष्टो भवति। अतः अहमेव बहु भवेयम् इति संकल्पम् कुरुता। प्रसिद्धिश्च यतः येन यदि सदैव सौम्येन तदैक्षत बहुस्यां प्रजायेय इति कृत्वा तत्तेजो सुजिता इति। पश्यन्तु, एकस्यैव सच्छब्दवाच्यस्य सदैव इति सच्छब्देन वाच्यस्य किमुक्तं? स्वयं बहु अभवम् इति वदति। मई बहुरूपेण अलग अलग शरीर धारण करके मई पहुंचा। मई शरीर धारण करके माने ये सब मेरा शरीर हो गए, तो मई अंतर्यामी हो गए। तो चेतनानां शरीरे अचेतनानां शरीरे भी अहमेव अस्मि, उनको संचालन करने के लिए। कहाँ पर? हृदि अवस्थितः। हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया। बोला? तो
मयि अहमेव बहु अभवम इति चेत् कोऽर्थः? मैं ही आपके रूप में आ गया हूँ, मैं ही इनके रूप में आ गया हूँ। तो सर्वज्ञ, सर्वशक्त, सर्वश्रेष्ठ, मैं तो अज्ञानी हूँ, असमर्थ हूँ। तो मेरे में बैठे नाम माम शरीर रूपेण उपादाय, मत् शरीरमपि शरीर रूपेण उपादाय, मदीयं भवनमपि शरीर रूपेण उपादाय सः अतिष्ठत्। स एव बहु अभवत्। जैसे माटी मृत्तिका घटरूपेण अभवत्, तथा परमपुरुषः जगद्रूपेण अभवत्। स्वयं संकल्प करके माटी के रूप में बन गया। माटी करने वाला जो है कुंभकारः, सः घटरूपेण भवितुं नार्हति, सः केवलं निमित्तकारणं भवति। परंतु अत्र भगवान निमित्तम् एवञ्च उपादानञ्च अभूत्, समवायिकारणमपि स्वयम् अभूत्। अतः अभिन्न निमित्तोपादानं ब्रह्म। निमित्तोपादान कारणत्वेन एकस्यैव सच्छब्दवाच्यस्य सदैव सौम्येनमग्र आसीत् एकमेवाद्वितीयं तदैक्षत बहुस्यां प्रजायेति। उतने में वहां से वहां तक में सच्छब्दवाच्य का उसका निमित्तोपादान कारणत्वं प्रतिपादितम्। तदपि कथं? सदैव इत्युक्तम्, एकमेव इत्युक्तम्, अद्वितीयम् इत्युक्तम्। एकमेव आसीत्, सदैव इदमग्रे आसीत् इति उपादानतां प्रतिपद्य अद्वितीयम् इति अन्यः निमित्तः नास्ति। निमित्तमपि अहमेव, एकमेव अस्ति। अद्वितीयम् इति निमित्तान्तर निषेधः। अन्यः निमित्तं निमित्तान्तरम्, निमित्तान्तरम् अन्यत् किमपि नास्ति, अहमेव केवलं ब्रह्म एकमेव निमित्तमस्ति। अधिष्ठात्रन्तरम्, अन्यः अधिष्ठाता अधिष्ठान्तरम्, अधिष्ठान्तरं प्रतिषिध्य। अधिष्ठानं इति चेत् निमित्तकारणम्, अधिष्ठाता इति चेत् निमित्तकारणम्। यत् तस्य प्रतिषेधं कृत्वा तदैक्षत बहुस्यां प्रजायेति। तदेव ऐक्षत, इच्छामकुरुता, सङ्कल्पमकुरुता, तत्तेजोसिता इति एकस्यैव प्रतिपादनात् अत्र ज्ञायते, प्रसिद्धिः ज्ञायते। तस्मात् यन्मूलाः जगज्जन्मस्थितिलयाः तद्ब्रह्म। यन्मूलाः जगज्जन्मस्थितिलयाः तद्ब्रह्म नाम अभिन्न निमित्तोपादान कारणत्वेन रूपेण प्रतिपादितस्य तस्य ब्रह्म जगज्जन्मस्थितिलयाः मूलः भवन्ति। यद् तत् कारणं तत् ब्रह्म इत्येवं रूपेण उपलक्षणविधया वक्तुं शक्यते। उपलक्षणमिदम् इत्यर्थः। तत् स्वनिमित्तोपादानभूतं वस्तु ब्रह्म इति लक्षयन्ति। स्वनिमित्तोपादानभूतं वस्तु ब्रह्म जगज्जन्मस्थितिलय कारणरूपेण विद्यमानं यद्वर्तते तत् जगज्जन्मस्थिति स्वनिमित्त उपादानभूतं, स्वयमेव निमित्तं स्वयमेव उपादानभूतं यद्वर्तते तदेव ब्रह्म इति ज्ञायते। ब्रह्मेति वस्तु लक्ष्यन्ते। जगन्निमित्तोपादानता आक्षिप्त जगज्जन्म निमित्तोपादानत्वं वर्तते इति चेत्, एकस्यैव भवति चेत्, तदाधारेण जगत्कृते निमित्तकारणमपि तदेव, उपादानकारणमपि तदेव इति चेत् तत् कारणभूतं यद्वर्तते तत् सर्वज्ञमेव भवेत्, सर्वशक्तमेव भवेत्, सत्यसङ्कल्पमेव भवेत्। विचित्रशक्तित्वात् विचित्रशक्तिः अस्ति चेदेव स्वयं निमित्तं स्वयम् उपादानं भवति, अन्यथा कथं भवति? यथा सः कीटविशेषः अस्ति खलु, कः? अष्टपदी। स्वयं स्वस्य सर्वं निमित्तं कृत्वा गृहादिकं निर्माति, स्वयमेव स्वकीय शरीरस्य अङ्गमेव उपादाय निमित्तं गृहस्य निर्माणं करोति।
तदङ्गात् तत् पृथक् नास्ति। यथा अष्टपदी कीटविशेषः स्वगृहं स्वयमेव निमित्तं भूत्वा स्वयमेव उपादानं भूत्वा निर्माति, तथा सम्पूर्णं जगत् तत् परं ब्रह्म स्वयमेव उपादानं भूत्वा स्वयमेव निमित्तं भूत्वा निर्माति, परमया करुणया निर्माति। तत्तु स्व आहारार्थमेव। अतः अत्र एतत् परं ब्रह्म विचित्रशक्ति आदि आकार बृहत्वेन प्रतिपन्नं ब्रह्म इति आक्षिप्तं भवति। अन्यथा तस्य कृते नाम जगन्निमित्तोपादानत्वं यस्य भवति एकस्यैव, तेन आक्षिप्तम् इदं बृहत्वम्। आक्षिप्तं नाम तेन उससे ही ये जानकारी में आ जाता है, उससे आक्षेपाद लब्धम। स्वनिमित्तोपादानभूतं भवति चेत् तद् ब्रह्म एतादृशं बृहदेव भवेत्, निरतिशयशक्तियुक्तं भवेत्, सर्वज्ञं भवेत्, सत्यसङ्कल्पं भवेत्। अन्यथा एकमेव निमित्तम् उपादानञ्च सर्वस्यापि कथं वा भवेत्? उतना सामर्थ्य तो उसमें आक्षिप्त हो जाता है, उतना सामर्थ्य तो उसमें हमें आशंका से ही समझ में आ जाता है। अतः प्रतिपन्नञ्च इदं ब्रह्म तादृशं ब्रह्म जन्मादीनां तथा प्रतिपन्नस्य लक्षणत्वेन, जन्मादीनां जन्मस्थितिलयानां तथा तथा प्रतिपन्नस्य लक्षणत्वेन न आकारान्तर प्रतिपत्तिरूपानुभवति। आकारान्तरेण प्रतिपन्नस्यैव खलु लक्षणमुच्यते, तदानीं तद् उपलक्षणं भवति। आकारान्तरेण अप्रतिपन्नस्य कथं भवति इत्युक्तम्, इदमेव लिलक्षैषितम् इत्युक्तम्। इदानीं एवं नास्ति, बृहत्वेन रूपेण अवगतं, तस्य आकारान्तरेण रूपेण प्रतिपन्नस्य एव इदं जगज्जन्मादिकारणत्वेन रूपेण लक्षणमुच्यते। अतः उपलक्षणं भवति। अतः आकारान्तर अप्रतिपत्तिरूपा आक्षेपः नास्ति। जन्मादीनां विशेषणतया लक्षणत्वेपि न कश्चित् दोषः। इतना ही होगा। जगज्जन्मादीनां विशेषणतया लक्षणत्वेपि न कश्चित् दोषः। जगज्जन्मादिकारणत्वम् अस्य विशेषणरूपं लक्षणम् इति उच्यते चेदपि दोषो नास्ति। क्यों? कैसे? लक्षणभूतान्यपि विशेषणानि स्वविरोधिव्यावृत्तं वस्तु लक्षयन्ति। लक्षणभूतं लक्षणम् इति भवति चेत् किं भवति? व्यावर्तकत्वं भवति। स्वस्य विरोधी यद्वर्तते तस्य तस्मात् व्यावृत्तिः भवति लक्षणम्। एषः साधुः इति चेत् साधुः कैः भिन्नत्वेन रूपेण उक्तः? यः दीक्षां न प्राप्तवान् तेभ्यः तस्मात् भिन्नत्वेन रूपेण उक्तः। तद्वर्गे योऽयं साधुर्वर्तते तमानया इति चेत् किं करोति? यः साधुना दीक्षितः नास्ति तं विहाय आनयति। तदानीं स्वविरोधी यद्वर्तते तद्व्यावृत्तमेव तत् उपपादयति। विशेषणं नाम व्यावर्तकं। कं व्यावर्तयति? स्वविरोधिनं व्यावर्तयति। अत्र किं लक्षणं? जन्मकारणं, स्थितिकारणं, लयकारणम् इत्येतदेव खलु अस्ति। जन्मकारणं ब्रह्म, स्थितिकारणं ब्रह्म, लयकारणं ब्रह्म, एतदेव खलु अस्ति। अतः वदति अज्ञातस्वरूपे वस्तुनि एकस्मिन् लिलक्षैषितेऽपि परस्परविरोध्यनेकविशेषणलक्षणत्वं न भेदमापादयति। विशेषणानाम् एकाश्रयतया प्रतीतेः एकस्मिन्नेव उपसंहारः। यद्यपि ज्ञातं स्वरूपं नास्ति, अज्ञातस्वरूपं यद्वर्तते तत्र अनेकविशेषणरूपेण उपपादनं क्रियते चेदपि अनेकविशेषणविशिष्टं
तदेकम् इत्यवगमने कोऽपि क्लेशो नास्ति। तद् एकमेव इत्यवगमने विरोधः यदि भवति तर्हि एव क्लेशः। विरोधः नास्ति चेत् तदानीं न भवति। अतः स्पष्टयन्ति अज्ञातस्वरूपेऽपि वस्तु अज्ञातं तस्यैव लक्षणं कर्तुम् इच्छति, लिलक्षयिषितं तदेव। तदानीं परस्पर अविरोधि, यदि परस्पर विरोधी भवति तदानीम् एकं न लक्षयति। खण्डो मुण्डः पूर्णसिंहः इत्यादिकं परस्परं विरुद्धं भवति, एकस्मिन् न भवितुमर्हति। अतः तत् एकं न लक्षयति। यदि एतादृशरूपेण परस्परविरोधो नास्ति तर्हि एकं लक्षयति, भेदं न आपादयति। स्थितिकारणत्वं, लयकारणत्वं, ब्रह्मकारणत्वं, सृष्टिकारणत्वम् इत्येवं रूपेण उच्यमानं लक्षणमपि विशेषणरूपेण उपलक्षणं न, विशेषणरूपेण उच्यमानं सर्वप्रथमम् उच्यमानं तथापि विरोधं न आपादयति। एकस्मिन्नेव भवति चेदपि नाम कोऽर्थः केवलम् उपलक्षणविधया इदं न लक्षयति, विशेषणविधयापि लक्षणं भवति, व्यावर्तकविधयापि भवितुमर्हति इति उपपादयति। उसका अर्थ ये है विशेषणानाम् एकाश्रयतया प्रतीतेः एकस्मिन्नेव उपसंहारात्। कथं? देवदत्तः श्यामः युवा लोहिताक्षः समपरिमाणः इति विरोधो नास्ति, अतः एकस्मिन् भवति। यदि अज्ञातः तदानीमपि भवति। सर्वप्रथममत्र आगतवान् देवदत्तं न जानात्येव अन्येन आकारेण, तत्कृते उच्यते श्यामो युवा लोहिताक्षः समपरिमाणः इति। किञ्चित् समयं स्वीकृत्य सर्वं पश्यति, जानाति एकस्मिन् विरोधो नास्ति, अतः अवगच्छति एव। अतः विशेषणविधयापि अवगन्तुं शक्नोति, विरोधो नास्ति चेत्। अतः वदति यत्र एकाश्रयतया प्रतीतेः एकस्मिन्नेव उपसंहारः। खण्डोमुण्डपूर्णशृङ्गो वृत्तो शृङ्गः इत्यत्र तु विरोधादेव गोव्यक्तिभेदमापादयति। खण्डोमुण्डपूर्णशृङ्गो गौः इति चेत् तदानीं खण्डत्वादिकम् एकस्मिन् न भवति। अतः खण्डो गौः अन्यः, मुण्डो गौः अन्यः, पूर्णशृङ्गो गौः अन्यः इत्येवं रूपेणैव अवजानति। अत्र तु कालभेदेन पश्यतु, अत्र तु विरोधो नास्ति। जगज्जन्मकारणत्वम् आदौ भवति, स्थितिकारणत्वं मध्ये भवति, लयकारणत्वं तु अन्ते भवति। एकस्मिन् समये एव जगज्जन्मस्थितिलयकारणत्वम् इति तु नास्ति एव। उत्पत्तिस्थितिलयाः एकस्मिन् न भवन्ति, न्यूनान्यूनम् एकस्मात् अपरस्मिन् क्षणभेदो अस्ति एव। अतः अत्र कालभेदेन जन्मादीनाञ्च न विरोधः, यतो वा इमानि भूतानि जायन्ति इत्यादि कारणवाक्येन प्रतिपन्नस्य, कारणवाक्यमिदं तेन प्रतिपन्नस्य जगज्जन्मादिकारणस्य ब्रह्मणः सकलेतरं व्यावृत्तं स्वरूपम् अभिधीयते सत्यं ज्ञानमनन्तं ब्रह्म इति। अग्रे इदं परं ब्रह्म जगज्जन्मादिकारणत्वेन रूपेण लक्षणत्वेन रूपेण अवगतं। तस्य अनितरसाधारणमपि स्वरूपम् इतरव्यावृत्तं स्वरूपम् उच्यते। किमिति? सत्यं ज्ञानमनन्तं ब्रह्म इति। सत्यम् इत्युच्यते असत्याद्व्यावृत्तं, ज्ञानम् इति चेत् अज्ञानाद्व्यावृत्तम्, अनन्तम् इति चेत् अन्ताद्व्यावृत्तम् इति एकं। वस्तुतः किं भवति? सत्यम् इति चेत् असत्यरूपेण विद्यमानं किमस्ति? सत्यं नाम किं? निरुपाधिकसत्तायोगी नाम यस्य सत्यम् इति चेत् कदापि असत्ता न भवति, नित्यम् इत्यर्थः। यद् तेन विकारास्पदं यद्वर्तते किं? जगत् अस्माकम् अचेतनं सर्वम्, अस्माभिः सर्वे अचेतनं सर्वम्, अचेतनं सर्वं। चेतनः तु विकारं न प्राप्नोति खलु, ज्ञानाकारः। अतः विकारास्पदं स्वरूपेण विकारः सर्वस्यापि अचेतनस्य भवति। अतः वदन्ति सत्यम् इत्यनेन असत्याद् व्यावृत्तम्। असत्यं किं? विकारास्पदं यद्यद् वर्तते तत्सर्वम् असत्यं। यद्
तेन विकारास्पदम् अचेतनम् अचेतनाद् व्यावृत्तं सत्यं ब्रह्म अचेतनाद् व्यावृत्तं ब्रह्म एवञ्च तत्संसृष्टः चेतनः अपि असत्यः एव क्योंकि ज्ञाने विकारः तस्य भवति इदानीं संकुचितं ज्ञानं तदानीं किञ्चित् विकसितं पुनः संकुचितं पुनः विकसितम् एवं रूपेण भवति अतः चेतनाचेतनयोः अपेक्षया भिन्नः परमचेतनः अयं कः परमपुरुषः अतः सत्यः इत्यनेन उच्यते सत्यः इत्यनेन असत्यात् चेतनाचेतनात् व्यावृत्तः भिन्नत्वं प्रोक्तम् नामान्तर अर्ह नामान्तर भजनार्ह अवस्थान्तरयोगेन तयोः पश्यन्तु नामान्तर अर्हत भजनं नामान्तर ग्राह्यः भवति अवस्थान्तरग्राह्यं भवति अचेतनम् एषः एतस्मिन् जन्मनि एतन्नाम्ना भवति अन्यस्मिन् जन्मनि अन्यनाम्ना भवति नामान्तरभजनार्हः वस्तु अपि एवमेव एषः एतस्मिन् अवस्थायाम् एवमस्ति किञ्चित् समयानन्तरं ज्ञानविकासः भवति पुनः किञ्चित् समयानन्तरं तामसगुणः भवति तमोगुणः भवति अतः ज्ञानं सङ्कुचितं भवति एवमेव अस्ति अतः अवस्थान्तरयोगः चेतनाचेतनयोः वर्तते अतः वदति नामान्तरभजनार्ह अवस्थान्तरयोगेन तयोः नाम चेतनाचेतनयोः निरुपाधिकसत्तायोगरहितत्वात् निरुपाधिकसत्तायोगः नास्ति सोपाधिकसत्तायोगः अस्ति किञ्चित् कालं भवति अनन्तरं न भवति सत्तायोग सत्यः नास्ति एषः असत्यः नाम निरुपाधिकसत्तायोगी न अतः निरुपाधिकसत्तायोगिनः योगी सोपाधिकसत्तायोगिनः ये वर्तन्ते तेभ्यः भिन्नः अयम् अतः सत्यः अतः व्यावृत्तिः जगज्जन्मस्थितिलयकारणत्वेन रूपेण लक्षितस्य तस्य परं ब्रह्म तत्त्वस्य कृते इदं लक्षणं व्यावर्तकं लक्षणम् असत्येभ्यः व्यावृत्तिः नाम चेतनाचेतनेभ्यः व्यावृत्तिः एकं द्वितीयं ज्ञानम् इत्युक्तं ज्ञानपदं नित्य असङ्कुचितज्ञानैकाकारम् आह नित्यं ज्ञानम् इति चेत् किं ज्ञानमेव स्वरूपं ज्ञानमेव स्वरूपम् इति चेत् कोऽर्थः अज्ञानस्य सम्बन्धः एव नास्ति अज्ञानस्य सम्बन्धः इति चेत् कोऽर्थः ज्ञानस्य सङ्कोचः नास्ति नित्यं ज्ञानस्य सङ्कोचरहितत्वं नित्यं ज्ञानस्य सङ्कोचरहितत्वं चेतनस्य नास्ति इदानीं सङ्कुचितं जातं नित्य मुक्तः भवति चेत् अनन्तरं नित्य असङ्कुचितज्ञानं यावत्पर्यन्तं मोक्षो न भवति तावत्पर्यन्तं सङ्कुचितं ज्ञानं बद्धावस्थायाम् अतः इदानीं तु चेतनात् अन्यः इत्युक्तं कीदृशचेतनात् बद्धात् अन्यः इदानीं वदति यः मुक्तः चेतनः वर्तते तस्मादपि अयं भिन्नः कः परमपुरुषः परं ब्रह्म तत् कथमुक्तं ज्ञानम् इत्यनेन उक्तं ज्ञानम् इत्यनेन नित्य असङ्कुचितज्ञानैकाकारमाह तेन कदाचित् सङ्कुचितज्ञानं कदाचित् कदा बद्धावस्थायां सङ्कुचितज्ञानत्वेन मुक्ताः व्यावृत्ताः मुक्तेभ्यः अपि अयं भिन्नः कुतः अयं ज्ञानम् इदं ज्ञानं ब्रह्म ज्ञानस्वरूपं ब्रह्म नित्य असङ्कुचितज्ञानस्वरूपं ब्रह्म अनन्तपदं नित्येभ्यः अपि व्यावृत्तं वदति एतत् मुक्तेभ्यः व्यावृत्तिः भवति इदानीं नित्येभ्यः व्यावृत्तिः नित्याः तु नित्य असङ्कुचितज्ञानाः नित्याः नित्यमुक्ताः अतः तेभ्यः अपि देशकालवस्तुपरिच्छेदस्वरूपमाह अनन्तः देशेन कालेन वस्तुना च परिच्छेदो यस्य नास्ति सः अनन्तः परिच्छेदं नाम इयत्ता परिमितिः सीमा नास्ति परमपुरुषस्य सगुणत्वात् स्वरूपस्य स्वरूपेण गुणैश्च आनन्त्यं तस्य परमपुरुषस्य गुणं गुणेनापि अनन्तः स्वरूपेणापि अनन्तः तेन
पूर्वपदद्वय व्यावृत्त कोटिद्वय विलक्षणाः के पूर्वपदद्वयं किं सत्यं ज्ञानम् अनन्तम् एताभ्यां व्यावृत्ताः के चेतना चेतनः नाम बद्धः चेतनः एवञ्च मुक्तः चेतनः कोटिद्वय विलक्षणाः के सातिशय स्वरूप स्वगुणाः नित्याः व्यावृत्ताः ये बेतेन बेति अतिशय विलक्षण ये बेति विलक्षण हो गया। अभी ये तीसरा नित्य जो है अतिशय सातिशय नित्य जो है नित्येभ्यः अपि अयं भिन्नः परमपुरुषः कथं तेपि नित्य असङ्कुचित परमपुरुषः नित्य असङ्कुचित ज्ञानस्वरूपः एतेषां तु परमपुरुष अधीन असङ्कुचितज्ञानादिकं नित्यानां कृते अतः कदाचित् सगुणत्वात् स्वरूपेण गुणैश्च आनन्त्यं तेषां कृते नास्ति अतः अनन्तः इति कथनेन नित्येभ्यः अपि अयं भिन्नः इति ज्ञातस्य तस्य कथं जन्मस्थितिलयकारणत्वेन रूपेण लिलक्षैषितस्य तस्य परं ब्रह्मतत्त्वस्य व्यावर्तकं लक्षणमुच्यते सत्यं ज्ञानमनन्तं ब्रह्म इति अतिव्याप्तिदोषनिवारणम् अनेन अन्योन्याश्रयदोषोऽपि नास्ति। आपने क्या बोला ये भी व्यावर्तक होगा वो भी व्यावर्तक होगा तो तदानीं अन्योन्याश्रयः इत्युक्तम् अतः तदपि न भवति इदानीमिति दर्शयितुमिति वक्ति सत्यं ज्ञानमनन्तं ब्रह्म इत्यनेन वाक्येन जगज्जन्मादिना अवगतस्वरूपं ब्रह्म सकलेतरवस्तुविसजातीयमिति लक्ष्यते इति न अन्योन्याश्रयम् अतः अन्योन्याश्रयणमपि नास्ति। अतः अत्र उपलक्षणविधया लक्षणतः ब्रह्म प्रतिपत्तुं शक्यम् इत्यपि वक्तुं शक्यते विशेषणतयापि ब्रह्म प्रतिपत्तुं शक्यम् तेन अत्र आकारान्तर अप्रतिपन्नस्य इत्याकारकस्य दोषस्यापि अवकाशो नास्ति यतोहि ब्रह्म इत्यनेनैव आकारान्तरेण प्रतिपन्नं भवति एवञ्च अन्योन्याश्रयदोषोऽपि नास्ति यतोहि इदं लक्षणतः अवगतं ब्रह्म एकं ब्रह्म विभिन्नलक्षणयुक्तत्वेन रूपेण अवगतं यद्वर्तते तत्कृते व्यावर्तकम् इदं सत्यं ज्ञानमनन्तं ब्रह्म इत्याकारकं लक्षणं भवति। सत्यपदेन चेतनाचेतनाद्व्यावृत्तिः ज्ञानपदेन नित्याद्व्यावृत्तिः अनन्तपदेन मुक्तेभ्यः व्यावृत्तिः इति एतादृशं व्यावर्तकं लक्षणमिदं भवति इति कृत्वा परस्पर अन्योन्याश्रयप्रसक्तिः अपि न भवति। अतः सकलजगजन्मादिकारणं निरवध्यं सर्वज्ञं सत्यसङ्कल्पं सर्वशक्तिब्रह्म लक्षणतः प्रतिपत्तुं शक्यम् इति सिद्धम् इति उपसंहारः। न शक्यते इति पूर्वपक्षः आसीत् प्रतिपत्तुं शक्यम् इत्येवं रूपेण सिद्धान्तः युक्तियुक्त्या प्रतिपादितः। तर्हि निर्विशेषवस्तुवादिनः वदन्ति खलु विशेषणरहितम् इदानीं तु विशेषणयुक्तं ब्रह्म इत्यभूत् जन्मस्थितिलयकारणं ब्रह्म इत्यभूत्। तर्हि जगत्कारणत्वम् उत्पत्तिकारणत्वं स्थितिकारणत्वं लयकारणत्वम् इत्येवं रूपेण परमपुरुषे परब्रह्मणि विशेषणम् अभूत्। एतेन आक्षिप्तं पुनः गुणादिकं भवति सर्वज्ञत्वं सत्यसङ्कल्पत्वं ज्ञायते सर्वशक्तिमत्वम् एवं किमपि हेयप्रत्यनीकत्वं सकलकल्याणगुणाकरत्वम् एतत् सर्वं भवति खलु। तर्हि निर्विशेषवादिनः ते कथं वदन्ति एतत् सर्वं विशेषणादियुक्तं ब्रह्म इति खलु भवति। तर्हि निर्विशेषवादिनां का गतिः? अतः तदपि वदन्ति ये तु निर्विशेषवस्तु जिज्ञास्यम् इति वदन्ति। जिज्ञास्यं ब्रह्म कीदृशं ब्रह्म जिज्ञास्यं निर्विशेषं ब्रह्म जिज्ञासं निर्विशेषं चेत् जिज्ञास्यमेव न भवति। यद् वदन्ति तन्मते ब्रह्म जिज्ञासा जन्माद्यस्य यतः इति उभयमपि असङ्गतम्। जन्माद्यस्य यतः ब्रह्म जिज्ञास्यमित्युक्तं विशेषणमेव नास्ति चेत् जिज्ञास्यं कथम्?
जिज्ञासा ही नास्ति तर्हि तु जिज्ञासा कस्य भवति यस्य किमपि विशेषणादिकं वर्तते गुणादिकं वर्तते तदाधारेण तद् जिज्ञास्यं गुण एव नास्ति चेत् विशेष एव नास्ति चेत् जिज्ञास्यं कथं गुण एव नास्ति चेत् तस्य लक्षणमिति कथमुच्यते व्यावर्तकरूपेण लक्षणं वक्तव्यं लक्षणम् उच्यते चेत् विशेषणाधारेणैव खलु उच्यते स्थितिकारणत्वं लयकारणत्वं सत्यत्वम् अनन्तत्वम् इत्यादिकं लक्षणं भवति चेत् विशेषणं भवति चेदेव खलु तद्भवति अतः उपपादयति अतः एतद् असङ्गतं स्यात् तन्मते निरतिशयं बृहत् ब्रह्मणं च ब्रह्म इति निर्वचनात् तञ्च ब्रह्म इत्युक्तं निरतिशयं बृहत् ब्रह्म निरतिशयबृहत्त्वं गुणः भवेत् तर्हि निर्विशेषं ब्रह्म इति कथमुच्यते वक्तुमेव न शक्यते तच्च ब्रह्म जगज्जन्मादिकारणं निरतिशयं ब्रह्म जगज्जन्मादिकारणम् इति वचनाच्च ब्रह्मजिज्ञासा अथातो ब्रह्मजिज्ञासा जन्नाद्यसेतः इदम् उभयमपि सूत्रं तेषां कृते सङ्गतमेव न भवति असङ्गतं स्यात् एवं एते अत्रैव न उत्तरेष्वपि कुत्र सूत्रादिषु ईक्षति कर्म व्यपदेशात् सः ईक्षणादिकं परमपुरुषस्य सङ्कल्पकर्तृत्वम् अधिकमुच्यते तत्सर्वं कथमुच्यते अग्रे अपि सूत्रगणेषु श्रुतिगणेषु ईक्षणाद्यन्वयदर्शनात् सूत्राणि सूत्रागत उदाहृतश्रुतयश्च न तत्र प्रमाणं कुत्र प्रमाणं निर्विशेषवस्तुनि प्रमाणं न भवति अतः निर्विशेषं ब्रह्म जिज्ञास्यम् इति कथं निर्विशेषं ब्रह्म लक्षणतः प्रतिपाद्यम् इति कथं निर्विशेष के लक्षण का मानना है तो कथं भवति जिज्ञासा भवति खलु अस्तु श्रुत्या न तर्केण वदामः इति चेत् युक्तिः भवति चेत् तर्को भवति चेत् तत्रापि विशेषणम् अपेक्षितम् अतः वदति तर्कश्च साध्यधर्म अव्यभिचारि साधनधर्म तर्कः इति उच्यते चेत् किं भवति साधनमपेक्षितं साधनधर्मेणैव साध्यधर्मस्य साधनं भवति साध्यः कः ईश्वरः ब्रह्म तत् केन साध्यते हेतुना हेतौ धर्मः भवेत् हेतौ धर्मः अस्ति चेत् हेतुगतधर्मेण साध्यगतधर्मस्य साधनं भवति अन्यथा तदपि न भवति अतः साधनधर्म साध्यधर्म अव्यभिचारी साधनधर्मः साध्यधर्मेण सहैव भवेत् साधनधर्मः साधनधर्मः साध्यधर्मेण सह नास्ति चेत् तेन न भवति हेतुः साध्येन सह भवेत् अन्यथा व्यभिचरितः हेतुः भवति अव्यभिचरितसाधनधर्मः एव साध्यधर्मं साधयति इति युक्तिः धर्मः एव नास्ति विशेषणमेव नास्ति निर्विशेषं तर्हि साधनधर्मेण साध्यधर्मस्य साधनं कथं भवति न भवत्येव अतः न निर्विशेषवस्तुनि तर्कः अपि न प्रमाणम् जगज्जन्मादि अस्तु न एवं नास्ति अथातो ब्रह्मजिज्ञासा जन्माद्यस्य यतः इत्यस्ति जन्मादि अस्ति खलु जन्मस्थितिलयः जन्मस्थितिलयः न जन्मस्थितिलयभ्रमः यतः तद्ब्रह्म इति वदामः आपको क्या लगता है जगत सृष्टि हो गया ऐसा लगता है जगत पालन हो रहा है ऐसा भ्रम लगता है लय होने वाला है ऐसा भी भ्रम है ये सभी भ्रम है क्योंकि जगत ही भ्रम है जगत भ्रमः अहमपि भ्रमः ममापि भ्रमः मम भवतां भ्रमः भवत्कृते मम भ्रमः आवयोः जगद्भ्रमः तो ये जगद्भ्रमः यतः तद्ब्रह्म ऐसा क्यों नहीं होगा जगत सृष्टि स्थिति लयाः लयादि भ्रमः यतः तद्ब्रह्म इति स्वेन उत्प्रेक्ष्य उच्यमानः पक्षः वो पक्ष ही नहीं स्वयं ऐसा कुछ कल्पना करते हैं उत्प्रेक्षितः नाम कल्पितः सोत्प्रेक्षा पक्षोपि भवति चेदपि वस्तुसिद्धिः नास्ति तद्ब्रह्म इति वदामः इत्यपि न भवति कुतः भ्रमः इति चेत् भ्रमस्य कृते मूलं वक्तव्यं ब्रह्मज्ञानं तु सत्यं नहीं तदस्तु भ्रमः कदा भवति अज्ञानेन भवति अज्ञानं तु धर्मः
मेरे में अज्ञान है तो ही ब्रह्म होगा ना, नहीं तो अज्ञानं नास्ति चेत् किं भवति? तत्र रज्जु सर्पभ्रमः भवति वा? न भवति। रज्जुर्यन्न सर्पः इति। रज्जौ सर्पभ्रमः कदा भवति? अज्ञानेन भवति। अतः भ्रममूलम् अज्ञानम्। अज्ञानस्य साक्षी ब्रह्म इति वक्तव्यम्। अज्ञानस्य साक्षी अहम, मुझे कैसे भ्रम हुआ? तो मैं ही, मुझे मालूम है, क्योंकि मैं गया वहाँ तो वो हिलने लगा। तो इसलिए ममोत्पन्नम ज्ञानम भ्रमः, इसलिए कौन साक्षी? मैं ही साक्षी हूँ। तो जगत ब्रह्म के लिए कौन साक्षी है? जो साक्षी है परब्रह्म वही है। अज्ञान साक्षी ब्रह्म इति वक्तव्यम्। अज्ञानं भ्रमस्य कृते मूलम्, अज्ञानस्य कृते साक्षी ब्रह्म इति वक्तव्यम्। अज्ञान साक्षी ब्रह्म इति अभ्युगन्तव्यम्। साक्षी इति भवति चेत् साक्षित्वं तस्मिन् अस्ति इत्यर्थः। साक्षित्वं नाम किं? प्रकाशकत्वम् इत्यर्थः। जब मुझे प्रकाश नहीं होगा तब मुझे वो ममोत्पन्नम ज्ञानम भ्रमः इति न भवति, है ना? मेरे में प्रकाश होता है तो ही ना होता है वो। मैं समीप में आ गया तो मुझे मालूम हो गया तो मुझे, मैं साक्षी हूँ, साक्षी में प्रकाशः गुणः अस्ति। तो ब्रह्म साक्षी चेत् ब्रह्मणि प्रकाशकत्वं गुणः अस्ति। प्रकाशकत्वं तो धर्मः, विशेषण है वो। निर्विशेषण कैसा होगा? समझ में आया? प्रकाशकैकरसेन इति उच्यते। प्रकाशत्वं तु प्रकाशम् इति चेत् जडाद् व्यावृत्तं। जडः अप्रकाशः, आत्मा प्रकाशः। प्रकाशत्वं जडाद् व्यावृत्तत्वं नाम लक्षणमागतं। लक्षणमागतं चेत् विशेषणमागतं। निर्विशेषं कथं ब्रह्म? स्वस्य परस्य च व्यवहार योग्यतापादन स्वभावेन भवति। प्रकाशकम् इति चेत् किं भवति? प्रकाश है तो वो अपने का भी प्रकाश करेगा, अपने से दूसरे का भी प्रकाश करेगा। तत् स्वप्रकाशं भवति। स्वस्य परस्य च व्यवहार योग्यताम् आनयति। जब प्रकाश है तो मैं मुझको समझ सकता और मुझको समझ के दूसरे को समझा भी सकता, है ना? यानी स्वस्य परस्य च व्यवहार आपादक योग्यतापादनमेव प्रकाशकत्वं। तत्तु गुणः, तत्तु विशेषणं। निर्विशेषं कथं? तथा सति सविशेषत्वम्। ऐसा होगा तो सविशेषत्वं। तदभावे वो नहीं है ही सब बोलेंगे प्रकाशतैव नास्ति। यदि प्रकाशतैव नास्ति वो साक्षी नहीं बन पाएगा। साक्षी नहीं तो अज्ञान साक्षी ब्रह्म इति वक्तुं न शक्यते। तर्हि अज्ञानमूलं भ्रमः तदाधारेण एतत् इत्यपि वक्तुं न शक्यते। एवञ्च भ्रमः जगत्सृष्टिस्थितिलय भ्रमः यतः तद्ब्रह्म इत्यपि वक्तुं न शक्यते। भवन्तः यथा कथमपि गच्छन्तु तर्हि तत् निर्विशेषं ब्रह्म इति साधयितुमेव न शक्यते। ब्रह्म निर्विशेषं यदि प्रकाशमपि न भवति इत्युच्यते तर्हि तत् तुच्छमेव स्यात्। ब्रह्म तुच्छम् इत्येवं रूपेण स्यात् अन्ततो गत्वा। अतः यदि प्रकाशता नास्ति चेत् तत् त्यजति। एतस्मात् किमपि प्रकाशो न भवति चेत् एनं किमपि स्थापयति वा? फेंक देगा। इससे कुछ अभी इसका काम कुछ नहीं है, क्योंकि आप बिगड़ गया, पूरा गया, रिपेयर योग्य भी नहीं है, छोड़ देते ना। एतत् प्रकाशकं नास्ति, किमपि कार्यं न करोति, त्यजति एव। अतः तुच्छदैव स्यात्। अतः तत् निर्विशेषं ब्रह्म तज्जिज्ञास्यं तस्य लक्षणतः प्रतिपत्तिः इत्यादिकं तु उपपादनार्हमेव न भवति निर्विशेषब्रह्मवादपक्षे इत्यपि अधिकम् एकं विशिष्टरूपम् अर्थतत्त्वम् उपपाद्य एतदधिकरणं समापयति इति जिज्ञासाधिकरणं। श्रीमते रामानुजाय नमः। अभी मैं साधारणतः मूलभाष्यस्य अर्थानुसन्धानं यथा भवेत् तथा प्रयत्नः कृतः। तदाधारेण अवलोकयन्तु। एकवारं भाषायां विद्यमानम् अनुवादमपि पश्यन्तु। तदाधारेण स्पष्टता भवति। तदाधारेण कण्ठस्थीकृतं यद्वर्तते तदपि दृढं भवति।
जय श्री स्वामी।